Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. Oh. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. We are doing the Ayodhya Kanda and we have completed first two sargas. Today we are intending to start the third sarga and complete it as well. So between four of you, we'll share the whole chapter. So, Lataji, you can start off. तेषामञ्जलिपद्मानि तेषामञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रगृहीतानि सर्वशः प्रतिगृह्याब्रवीद् राजा प्रतिगृह्याब्रवीत् राजा तेभ्यः प्रियहितं वचः तेभ्यः प्रियहितं वचः अहोऽस्मि परमप्रीतः अहोऽस्मि परमप्रीतः प्रभावश्चातुलो मम प्रभावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रम् यन्मे ज्येष्ठं प्रियं पुत्रम् यौवराज्यस्थमिच्छथ यौवराज्यस्थमिच्छथ इति प्रत्यर्चितान् राजा इति प्रत्यर्चितान् राजा ब्राह्मणानिदमब्रवीत् ब्राह्मणानिदमब्रवीत् वसिष्ठं वामदेवं च वसिष्ठं वामदेवं च तामेवोपशृण्वता तेषामेवोपशृण्वताम् चैत्रश्रीमानयं मासः चैत्रश्रीमानयं मासः पुण्यः पुष्पितकाननः पुण्यः पुष्पितकाननः यौवराज्याय रामस्य यौवराज्याय रामस्य सर्वमेवोपकल्प्यताम् And do these four.
तेषामञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्याब्रवीत् राजा तेभ्यः प्रियहितं वचः अहोस्मि परमप्रीतः प्रभावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्थमिच्छथ इति प्रत्यर्चितान् राजा ब्राह्मणानिदमब्रवीत् वसिष्ठं वामदेवं च तेषामेवोपशृण्वतां चैत्रश्रीमानयं मासः पुण्यः पुष्पितकाननः यौवराज्याय रामस्य सर्वमेवोपकल्प्यताम्. Answering the salutations of them all in the form of the hollow of their palms joined together in the shape of a lotus bud and placed on their forehead, the Emperor Dasharatha addressed to them the following agreeable and well-meaning reply. Ah, I feel supremely pleased and incomparable is my fortune in that you all desire my eldest and favorite son, Sri Rama, to be installed in the office of Prince Regent. Having thus returned the honor done by them, the citizens of Ayodhya and the people hailing from the countryside, the emperor spoke as follows to Vasishtha, Vamadeva, and other Brahmanas within the very hearing of the former, the people of the Ayodhya and the countryside. The present is the splendid and sacred month of Chaitra, roughly corresponding to March of the Gregorian calendar, when the woodlands are adorned with the blossoms as a mark of rejoicing. Let everything indeed be got ready for the installation of Sri Ram in the office of Prince Regent. तेषामञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्याब्रवीद् राजा तेभ्यः प्रियहितं वचः अहोस्मि परमप्रीतः भावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्थमिच्छथ इति प्रत्यर्चितान् राजा ब्राह्मणानिदमब्रवीत् वसिष्ठं वामदेवं च तेषामेवोपशृण्वताम् चैत्रश्रीमानयं मासः पुण्यः पुष्पितकाननः यौवराज्याय रामस्य सर्वमेवोपकल्प्यताम्. Next, you'll do now till verse number 10, Lataji. राज्ञस्तु परते वाक्ये राज्यस्तु परते वाक्ये जनघोषो महानभूत् जनघोषो महानभूत् शनैस्तस्मिन् प्रशान्ते च शनैस्तस्मिन् प्रशान्ते च शनैस्तस्मिन् शनैस्तस्मिन् प्रशान्ते च जनघोषे जनाधिपः जनघोषे जनाधिपः वसिष्ठं मुनिशार्दूलम् राजा वचनमब्रवीत् अभिषेकाय रामस्य यत्कर्म सपरिच्छदम् तदद्य भगवन् सर्वम् आज्ञापयितुमर्हसि तच्छ्रुत्वा भूमिपालस्य वसिष्ठो मुनिसत्तमः आदिदेशाग्रतो राज्ञः स्थितान् कृताञ्जलीन् सुवर्णादीनि रत्नानि बलीन् सर्वौषधीरपि शुक्लमाल्यानि लाजांश्च
च मधुसर्पिषी पृथक् च मधुसर्पिषी महतानि च वासांसि आहतानि च वासांसि रथं सर्वायुधान्यपि रथं सर्वायुधान्यपि चतुरङ्गबलं चैव चतुरङ्गबलं बलं चैव गजं च शुभलक्षणम् गजं च शुभलक्षणम् चामरव्यजने चोभे चामरव्यजने चोभे भजन् छत्रं च पाण्डुरम् ध्वजं छत्रं च पाण्डुरम् राज्ञस्तु परते वाक्ये जनघोषो महानभूत् शनैस्तस्मिन् प्रशान्ते च जनघोषे जनाधिपः वसिष्ठं मुनिशार्दूलं राजा वचनमब्रवीत् अभिषेकाय रामस्य यत्कर्म सपरिच्छदं तदद्य भगवन् सर्वम् आज्ञापयितुमर्हसि तच्छ्रुत्वा भूमिपालस्य वसिष्ठो मुनिसत्तमः आदिदेशाग्रतो राज्ञः स्थितान् युक्तान् कृताञ्जलीन् सुवर्णादीनि रत्नानि बलीन् सर्वौषधीरपि शुक्लमाल्यानि लाजांश्च पृथक् च मधुसर्पिषी आहतानि च वासांसि रथं सर्वायुधान्यपि चतुरङ्गबलं चैव गजं च शुभलक्षणं चामरव्यजने चोभे ध्वजं छत्रं च पाण्डुरम् ललितमा 11 to 15 शतं च शातकुम्भानाम् शतं च शातकुम्भानाम् कुम्भानामग्निवर्चसाम् हिरण्यशृङ्गमृषभम् हिरण्यशृङ्गमृषभम् समग्रं व्याघ्रचर्म च समग्रं व्याघ्रचर्म च यच्चान्यत् किञ्चिदेष्टव्यम् यच्चान्यत् किञ्चिदेष्टव्यम् तत्सर्वमुपकल्प्यताम् तत्सर्वमुपकल्प्यताम् उपस्थापयत प्रातः उपस्थापयत प्रातः अग्न्यगारे महीपतेः अग्न्यगारे महीपतेः तः पुरस्य द्वाराणि अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च सर्वस्य नगरस्य च चन्दनस्रग्भिरर्च्यन्ताम् चन्दनस्रग्भिरर्च्यन्ताम् धूपैश्च घ्राणहारिभिः धूपैश्च घ्राणहारिभिः प्रशस्तमन्नं गुणवत् प्रशस्तमन्नं गुणवत् दधिक्षीरोपसेचनम् दधिक्षीरोपसेचनम् द्विजानां शतसाहस्रम् द्विजाणां शतसाहस्रम् यत्र काममलं भवेत् यत्प्रकाममलं भवेत् तत्कृत्य द्विजमुख्यानाम् सत्कृत्य द्विजमुख्यानाम् श्वः प्रभाते प्रदीयताम् श्वः प्रभाते प्रदीयताम् कृतं दधिचलाजाश्च घृतं दधिचलाजाश्च क्षिणाश्चापि पुष्कलाः दक्षिणाश्चापि पुष्कलाः शतं च शातकुम्भानाम्
कुम्भानामग्निवर्चसाम् हिरण्यशृङ्गमवृषभम् समग्रं व्याघ्रचर्म च यच्चान्यत् किञ्चिदेष्टव्यम् तत्सर्वमुपकल्प्यताम् उपस्थापयतः प्रातः अग्न्यगारे महीपतेः अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्रग्भिरर्च्यन्ताम् धूपैश्चक्राणहारिभिः प्रशस्तमन्नं गुणवत् तदधिक्षीरोपसेचनम् द्विजानौशतसाहस्रम् यत् प्रकाममलं भवेत् सत्कृत्य द्विजमुख्यानां श्वः प्रभाते प्रदीयताम् घृतं दधिचलाजाश्च दक्षिणाश्चापि पुष्कलाः. The emperor, Pushkalaha, full it is, not to stop. The emperor's statement, having ended there, actually issued forth a loud clamor from men. And that clamor of men, having died out by degrees, Dasharatha, the ruler of men, addressed the following words to sage Vasishtha, a veritable tiger among hermits, as also to Vamadeva. Be pleased, O venerable sir, to enjoin all the traditional ceremonials which are required according to the Shastras for the installation of Sri Rama as Prince Regent, along with the accessories that will be required for conducting the ceremonial. Hearing the aforesaid submission of Dasharatha, the ruler of the earth, Vasishtha, the foremost of sages, commanded the ministers, Sumantra and others, authorized in his behalf, who stood with joined palms in front of the emperor. Please get ready gold and other precious substances, oblations to be offered to the gods, as well as all the medicinal herbs essential for the installation ceremony, white flowers and parched grains of paddy, as also honey and ghee kept apart, nay, pieces of brand new, unbeaten cloth, a chariot, as also all kinds of weapons, as well as the army consisting of all its four limbs, that is, horses, elephants, chariots, and infantry. Again, an elephant endowed with auspicious bodily marks, a pair of each of whisks made of a yak's tail, and fans, both a flag and a white umbrella, nay, 100 gold pitchers, effulgent as fires, a bull with gold-plated horns, and a whole lion's skin with nails, etc., intact, and everything else, such as sandal paste that may be desirable. Keep all these requisites ready next morning at or about the royal fire sanctuary. Let the gates and doorways of the gynecium, as well as of the whole city, be decorated with sandal paste and garlands, as well as the fumes of incense ravishing the olfactory sense. Let the excellent and wholesome rice cooked in milk and curds may fully suffice for lack of brahmanas, as well as ghee, curds, and parched grains of paddy be served up with respect, and dakshinas on a liberal scale given to the foremost of brahmanas tomorrow morning. राज्ञस्तु पुरते वाक्ये जनघोषो महानभूत् शनैस्तस्मिन् प्रशान्ते च जनघोषे जनाधिपः वसिष्ठं मुनिशार्दूलम् राजा वचनमब्रवीत् अभिषेकाय रामस्य यत्कर्म सपरिच्छदम् तदद्य भगवन् सर्वम् आज्ञापयितुमर्हसि तच्छ्रुत्वा भूमिपालस्य वसिष्ठो मुनिसत्तमः आदिदेशाग्रतो राज्ञः स्थितान् युक्तान् कृताञ्जलीन् सुवर्णादीनि रत्नानि बलीन् सर्वौषधीरपि शुक्लमाल्यानि लाजांश्च पृथक् च मधुसर्पिषि आहतानि च वासांसि रथं सर्वायुधान्यपि चतुरङ्गबलं चैव गजं च शुभलक्षणं चामरव्यजने चोभे ध्वजं छत्रं च पाण्डुरं शतं च शातकुम्भानां कुम्भानामग्निवर्चसा
हिरण्यशृङ्गमृषभम् समग्रं व्याघ्रचर्म च यच्चान्यत् किञ्चिदेष्टव्यम् तत्सर्वमुपकल्प्यता उपस्थापयतः प्रातः अग्न्यगारे महीपतेः अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्रग्भिरर्च्यन्ताम् रूपैश्च घ्राणहारिभिः प्रशस्तमन्नं गुणवत् दधिक्षीरोपसेचनम् द्विजानां शतसाहस्रम् यत्प्रकाममलं भवेत् सत्कृत्य द्विजमुख्यानां श्वप्रभाते प्रदीयताम् घृतं दधिचलाजाश्च दक्षिणाश्चापि पुष्कला. Continue 16 to 20. सूर्येभ्युदितमात्रेष्वः सूर्येऽभ्युदितमात्रेष्वः भविता स्वस्ति वाचनम् भविता स्वस्ति वाचनम् ब्राह्मणाश्च निमन्त्र्यन्ताम् ब्राह्मणाश्च निमन्त्र्यन्ताम् कल्प्यन्तामासनानि च कल्प्यन्तामासनानि च आबध्यन्तां पताकाश्च आबध्यन्ताम् पताकाश्च राजमार्गश्च शिच्यताम् राजमार्गश्च सिच्यताम् सर्वे च तालापचराः सर्वे च तालापचराः गणिकाश्च स्वलङ्कृताः गणिकाश्च स्वलङ्कृताः कक्ष्यान् द्वितीयामासाद्य कक्ष्यान् द्वितीयामासाद्य ठन्तु नृपवेश्मनः तिष्ठन्तु नृपवेश्मनः देवायतनचैत्येषु देवायतनचैत्येषु तान्न भक्ष्याः सदक्षिणाः तान् भक्ष्याः सदक्षिणाः उपस्थापयितव्या स्युः उपस्थापयितव्या स्युः माल्ययोग्याः पृथक् पृथक् माल्ययोग्याः पृथक् पृथक् दीर्घासि बद्धगोधाश्च घासि बद्धगोधाश्च सन्नद्धा मृष्टवाससः सन्नद्धा मृष्टवाससः महाराजाङ्गनौ शूराः महाराजाङ्गणौ शूराः प्रविशन्तु महोदयम् प्रविशन्तु महोदयम् एवं व्यादिश्य विप्रौतु एवं व्यादिश्य विप्रौतु प्रियास्तत्र विनिष्ठितौ प्रियास्तत्र विनिष्ठितौ सूर्येऽभ्युदितमात्रेष्वः भविता स्वस्ति वाचनम् ब्राह्मणाश्च निमन्त्र्यन्ता कल्प्यन्तामासनानि च आबध्यन्तां पताकाश्च राजमार्गश्च सिच्यताम् सर्वे च तालापचराः गणिकाश्च स्वलङ्कृता कक्ष्यान् द्वितीयामासाद्य तिष्ठन्तु नृपवेश्मनः देवायतनचैत्येषु सान्न भक्ष्याः सदक्षिणाः उपस्थापयितव्या स्युः माल्ययोग्याः पृथक् पृथक् दीर्घासि बद्धगोधाश्च सन्नद्धा मृष्टवाससः महाराजाङ्गणौ शूराः प्रविशन्तु शूराः महाराजाङ्गणौ शूराः प्रविशन्तु महोदयम्
एवं व्यादिश्य विप्रौ तु क्रियास्तत्र विनिष्ठितौ. Radhakrishnan ji, 21 to 25. Yeah, we'll do 21 to 25 and then 26 to 30. Chakratushchaiva yachesham चक्रदुश्चैव यच्चेषम् पार्थिवाय निवेद्य च पार्थिवाय निवेद्य च कृतमित्येव चाब्रूताम् कृतमित्येव चाब्रूताम् अभिगम्य जगत्पतिम् अभिगम्य जगत्पतिम् यथोक्तवचनं प्रीतौ यथोक्तवचनं प्रीतौ हर्षयुक्तौ द्विजोत्तमौ हर्षयुक्तौ द्विजोत्तमौ ततः सुमन्त्रं द्युतिमान् ततः सुमन्त्रं द्युतिमान् राजा वचनमब्रवीत् राजा वचनमब्रवीत् रामः कृतात्मा भवता रामः कृतात्मा भवता शीघ्रमानीयतामिति शीघ्रमानीयतामिति स तथेति प्रतिज्ञाय स तथेति प्रतिज्ञाय मन्त्रो राजशासना सुमन्त्रो राजशासनाम् सुमन्त्रो रामन्तत्रा sorry say सुमन्त्रो स तथेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामन्तत्रानयान् चक्रे रामन्तत्रानयां चक्रे रथेन रथिनां वरम् रथेन रथिनां वरम् अथ तत्र सहासीनाः अथ तत्र सहासीनाः तदा दशरथं नृपम् तदा दशरथं नृपम् I think you can do this much so that we can read the meaning and complete till here. चक्रदुश्चैव यच्छेषं पार्थिवाय निवेद्य च कृतमित्येव चाब्रूताम् अभिगम्य जगत्पतिम् यथोक्तवचनं प्रीतौ हर्षयुक्तौ द्विजोत्तमौ ततः सुमन्त्रं द्युतिमान् राजा वचनमब्रवीत् रामः कृतात्मा भवता शीघ्रमानीयतामिति स तथेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामन्तत्रानयां चक्रे रथेन रथिनां वरम् अथ तत्र सहासीनाः तदा दशरथं नृपम्. From 16 we are going to do. As soon as the sun rises tomorrow, there will be Swasti Vachan, a religious rite preparatory to any religious or solemn observance in which blessings are invoked on the individual to be consecrated for the observance. And let Brahmanas be invited for the purpose and seats provided for them. Nay, let buntings be strung everywhere and let the main road be sprinkled with water to prevent dust being raised by the traffic. Again, reaching the second enclosure of the king's palace, the first one being selected for the installation ceremony and therefore exclusively occupied by the Brahmanas, let the male dancers and the dancing girls, beautifully adorned, wait there to discharge their duty when asked to do so. Let the images of deities deserving worship through flowers and installed in temples and at crossroads be worshipped severally and served with cooked rice and other dishes requiring mastication and offered presents in the shape of money too. Let armored warriors armed with long sword and wearing gloves of iguana skin and clad in clean uniform enter the emperor's courtyard full of great jubilation. Having enjoined as aforesaid,
the rites to be performed for the occasion, the two Brahmanas, Vasishtha and Vamadeva, personally did what yet remained to be done, while keeping seated there, after making it known to the king, of course. Nay, approaching with the delighted mind, Dasharatha, the ruler of the world, Vasishtha and Vamadeva, the foremost of Brahmanas, full of joy in their expression, informed him that everything had been done as enjoined. The glorious emperor then spoke to Sumantra as follows: Let Ram, of disciplined mind, be speedily brought by you in my presence. Saying in reply, Amen, Sumantra brought Sri Ram, the foremost of car warriors, in a chariot under the emperor's order to the council chamber. From 16 we will be reading now. सूर्येभ्युदितमात्रेष्वः भविता स्वस्ति वाचनम् ब्राह्मणाश्च निमन्त्र्यन्ताम् कल्प्यन्तामासनानि च आबध्यन्ताम् पताकाश्च राजमार्गश्च सिच्यता सर्वे च तालापचराः गणिकाश्च स्वलङ्कृताः कक्ष्यां द्वितीयामासाद्य तिष्ठन्तु नृपवेश्मनः देवायतनचैत्येषु सान्नभक्ष्यासदक्षिणाः उपस्थापयितव्याः स्युः माल्ययोग्याः पृथक् पृथक् दीर्घासि बद्धगोधाश्च सन्नद्धा मृष्टवाससः महाराजाङ्गनं शूराः प्रविशन्तु महोदयम् एवं व्यादिश्य विप्रौतु क्रियास्तत्र विनिष्ठितौ चक्रतुश्चैव यच्छेषम् पार्थिवाय निवेद्य च कृतमित्येव चाब्रूताम् अभिगम्य जगत्पतिम् यथोक्तवचनं प्रीतौ हर्षयुक्तौ द्विजोत्तमौ ततः सुमन्त्रं द्युतिमान् राजा वचनमब्रवीत् रामः कृतात्मा भवता शीघ्रमानीयतामिति स तथेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामं तत्रानयाञ्चक्रे रथेन रथिनां वरम् अथ तत्र सहासीनाः तदा दशरथं नृपम्. Continue. प्राच्योदीच्या प्रतीच्याश्च प्रदीच्याश्च दाक्षिणात्याश्च भूमिपाः दाक्षिणात्याश्च भूमिपाः म्लेच्छाश्चार्याश्च ये चान्ये म्लेच्छाश्चार्याश्च ये चान्ये वनशैलान्तवासिनः वनशैलान्दवासिनः उपासाञ्चक्रिरे सर्वे उपासाञ्चक्रिरे सर्वे तन्देवा वासवं यथा तन्देवा वासवं यथा तेषां मध्ये स राजर्षिः तेषां मध्ये स राजर्षिः मरुतामिव वासवः मरुतामिव वासवः प्रासादस्थो दशरथः प्रासादस्थो दशरथः ददर्शायान्तमात्मजम् गन्धर्वराजप्रतिमम् लोके विख्यातपौरुषम् दीर्घबाहुं महासत्त्वम् मत्तमादङ्गगामिनम् चन्द्रकान्ताननं रामम् अतीव प्रियदर्शनम् रूपौदार्यगुणैः पुंसाम्
दृष्टिचित्तापहारिणम् दृष्टिचित्तापहारिणम् कर्माभितप्ताः पर्जन्यम् कर्माभिताप्ताः पर्जन्यम् तप्ता not ताप्ता क- कर्माभि कर्माभितप्ताः पर्जन्यम् खादयन्तमिव प्रजाः ह्लादयन्तमिव प्रजाः न ततर्पसमायान्तम् न तदर्पसमायान्दम् पश्यमानो नराधिपः पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तु अवतार्य सुमन्त्रस्तु राघवं स्यन्दनोत्तमात् राघवं स्यन्दनोत्तमात् प्राच्योदीच्या प्रदीच्याश्च दक्षिणात्याश्च भूमिपाः म्लेच्छाश्चार्याश्च ये चान्ये वनशैलान्दवासिनः उपासां चक्रिरे सर्वे तन्देवा वासवै यथा तेषां मध्ये स राजर्षिः मरुदामिव वासवः प्रासादस्थो दशरथः ददर्शायन्तमात्मजम् गन्धर्वराज गन्धर्वराजप्रतिमं लोके विख्यातपौरुषं दीर्घबाहुं महासत्त्वं मत्तमादङ्गगामिनं चन्द्रकान्ताननं रामम् अतीव प्रियदर्शनं रूपौदार्यगुणैः पुंसां दृष्टिचित्तापहारिणम् कर्माभितप्तः पर्जन्यम् ह्लादयन्तमिव प्रजाः न तदर्पसमायान्तम् पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तु राघवं स्यन्दनोत्तमात् Thank you, Jay. The kings belong to all the four quarters, that is east, north, west, and south, Mlechas, as well as Aryas and other living on the verge of mountain and in the presence of a forest, who were comfortably seated there on that occasion, all now danced attendance upon the aforesaid Emperor Dasharath as gods wait upon Indra, the ruler of gods. Seated in his palace in their midst, as Indra in the midst of gods, Dasharath saw coming towards him his eldest son Sri Ram, who vied with the ruler of Gandharvas in his comeliness of form, etc., whose prowess was widely known in the universe, who was endowed with unusually long arms and possessed of great might, who walked like an elephant in drut, whose face was lovelier than the moon, nay, who had the most pleasing aspect, who attracted the eyes and mind of men by his comeliness of form, liberality, and other virtues, and who delighted the people, even as cloud delights those scorched by sunshine. Rachodicha pratichascha dakshinatyascha bhumipaha लेच्छाश्चार्याश्च ये चाम्ये वनशैलान्तवासिनः उपासाञ्चक्रिरे सर्वे तन्देवा वासवै यथा तेषां मध्ये स राजर्षिः मरुतामिव वासवः प्रासादस्थो दशरथः ददर्शायान्तमात्मजम् गन्धर्वराजप्रतिमम् लोके विख्यातपौरुषम् दीर्घबाहुं महासत्त्वं मत्तमातङ्गगामिनं चन्द्रकान्ताननं रामम् अतीव प्रियदर्शनं रूपौदार्यगुणैः पुंसां दृष्टिचित्तापहारिणं घर्माभितप्ताः पर्जन्यं ह्लादयन्तमिव प्रजाः.
Sajeev ji. 31 to 35 first, and then 36 to 40. Pitu samipam gachantam. पितुः समीपं गच्छन्तं Pranjali prishtatonvagat. प्राञ्जलिः पृष्ठतोऽङ्गगात् Satam kailasa shringabham. सतं कैलासशृङ्गाभं Prasadam raghunandanaha. प्रासादं रघुनन्दनः Aruroha nrupandrashtum. आरुरोह नृपं द्रष्टुं Sahasa tena raghavaha. सहसा तेन राघवः सप्राञ्जलिरभिप्रेत्य सप्राञ्जलरभिप्रेत्य सप्राञ्जलिरभिप्रेत्य प्रणतः पितुरन्तिके प्रणतः पितुरन्तिके रामस्वं श्रावयन् रामः नाम स्वं श्रावयन् रामः ववन्दे चरणौ पितुः ववन्दे चरणौ पितुः तं दृष्ट्वा प्रणतं पार्श्वे तं दृष्ट्वा प्रणतं पार्श्वे कृताञ्जलिपुटं नृपः कृताञ्जलिपुटं नृपः गृहाञ्जलौ गृह्याञ्जलौ समाकृष्य सस्वजे प्रियमात्मजम् सस्वजे प्रियमात्मजम् तस्मै चाभ्युद्यतं सम्यक् तस्मै चाभ्युद्यतं सम्यक् मणिकाञ्चनभूषितम् मणिकाञ्चनभूषितम् विदेशराजारुचिरम् दिदेशराजारुचिरम् रामाय परमासनम् रामाय परमासनम् तथासनवरं प्राप्य तथासनवरं प्राप्य व्यदीपयत राघवः व्यदीपयत राघवः पितुः समीपं गच्छन्तं प्राञ्जलिः पृष्ठतोऽन्वगात् सतं कैलासशृङ्गाभं प्रासादं रघुनन्दनः आरुरोह नृपं द्रष्टुं सहसा तेन राघवः सप्राञ्जलिरभिप्रेत्य प्रणतः पितुरन्तिके नाम स्वं श्रावयन् रामः ववन्दे चरणौ पितुः तं दृष्ट्वा प्रणतं पार्श्वे कृताञ्जलिपुटं नृपः गृह्याञ्जलौ समाकृष्य सस्वजे प्रियमात्मजं तस्मै चाभ्युद्यतं सम्यक् मणिकाञ्चनभूषितम् विदेशराजारुचिरं रामाय परमासनं तथासनवरं प्राप्य व्यदीपयत राघवः स्वयैव प्रभया मेरुम् स्वयैव प्रभया मेरु प्रभ द्विपद उदये विमलो रविः उदये विमलो रविः तेन विभ्राजिता तत्र सा सभापि व्यरोचत सा सभापि व्यरोचत पिव्यो अगेन द्विपद विमलग्रहनक्षत्रा शारदी द्यौरिवेन्दुना तं पश्यमानो नृपतिः तुतोष प्रियमात्मजम् प्रिय अगेन द्विपद अलङ्कृतमिवात्मानम् आदर्शतल संस्थितम्
सतं सुस्थितमाभाष्य सतं सुस्थितमाभाष्य पुत्रं पुत्रवतां वरः पुत्रं पुत्रवतां वरः उवाचेदं वचो राजा उवाचेदं वचो राजा देवेन्द्रमिव कश्यपः देवेन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्याम् ज्येष्ठायामसि मे पत्न्यां सदृश्यां सदृशः सुतः सदृश्यां सदृशः सुतः उत्पन्नस्त्वं गुणज्येष्ठः उत्पन्नस्त्वं गुणज्येष्ठः मम रामात्मजः प्रियः मम रामात्मजः प्रियः त्वया यतः प्रजाश्चेमाः त्वया यतः प्रजाश्चेमाः स्वगुणैरनुरञ्जिताः स्वगुणैरनुरञ्जिताः स्वयैव प्रभया मेरु उदये विमलो रविः तेन विभ्राजिता तत्र मेरु मेरु सारी मेरुं मेरुं मेरुम् ओके स्वयैव प्रभया मेरुम् उदये विमलो रविः तेन विभ्राजिता तत्र सा सभापि व्यरोचत विमलग्रहणक्षत्रा शारदी द्यौरिवेन्दुना तं पश्यमानो नृपतिः तुतोषप्रियमात्मजम् प्रिय तुतोषप्रियमात्मजम् अलङ्कृतमिवात्मानम् आदर्शतलसंस्थितं सतं सुस्थितमाभाष्य पुत्रं पुत्रवतां वरः उवाचेदं वचो राजा देवेन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्यां सदृश्यां सदृशः सुतः उत्पन्नसत्त्वं उत्पन्नस्त्वं गुणज्येष्ठः मम रामात्मजः प्रियः त्वया यतः प्रजाश्चेमाः स्वगुणैरनुरञ्जिताः. Thank you, Sajid. Nikhilaji, that one verse you do. Tasmatvam pushya yogena तस्मात्त्वं पुष्ययोगेन यौवराज्यमवाप्नुहि यौवराज्यमवाप्नुहि कामतस्त्वं प्रकृत्यैव कामतस्त्वं प्रकृत्यैव निर्णीतो गुणवानिति निर्णीतो गुणवानिति तस्मात्त्वं पुष्ययोगेन यौवराज्यमवाप्नुहि कामतस्त्वं प्रकृत्यैव निर्णीतो गुणवानिति. Dasharat, ruler of men, did not feel sated as he saw Ram coming in a befitting manner. Helping Sri Ram to alight from his excellent chariot, Sumantra, for his part, followed with joined palms at his heels, even as he walked into the presence of his father, Emperor Dasharat. In order to see the emperor, the aforesaid Ram, the scion of Raghu, the foremost of men, went up along with Sumantra straight to the well-known palace, which looked like the peak of Mount Kailasa because of its white color. Making his way with joined palms to the presence of his father and falling prostrate, the celebrated Sri Ram bowed at the latter's feet, mentioning his own name. Seeing him lying prostrate by his side with his joined palms, the king, the ruler of men, took him by his joined palms and drawing him near, hugged his beloved son. Nay, the emperor offered to the said Sri Ram a splendid and excellent seat, beautifully inlaid with gems and gold, and already kept ready by his servants. Mounting the princely seat, Sri Ram, a scion of Raghu,
illuminated by his own effulgence in the same way as the clear sun would illumine Mount Meru at dawn. Illumined by him, that assembly too shone brightly on that occasion, even as the autumnal sky, spangled with bright planets and stars, would shine all the more brightly when illumined by moon. The emperor rejoiced to see his beloved son, even as one would rejoice to see oneself decked with ornaments reflected on the surface of a mirror. Addressing his aforesaid son, comfortably seated, Dasharath, the foremost of those blessed with the son, spoke as follows, even as sage Kashyapa would address his eldest son Indra, the ruler of gods. You have been born of my senior-most wife Kausalya, who is worthy of me in every wise, as a son equally worthy of myself. Being senior-most in virtues as well, O Ram, you are my favorite son. Since all these people assembled here have been gratified by you through your excellences, therefore accept you the office of Prince Regent tomorrow, when the moon appears in conjunction with the constellation Pushya. You have been adjudged to be abundantly rich in excellences by your very disposition. We'll start from verse 30 to read. नततर्पसमायान्तं पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तु राघवं स्यन्दनोत्तमात् पितुः समीपं गच्छन्तं प्राञ्जलिः पृष्ठतोऽन्वगात् सतं कैलासशृङ्गाभं प्रासादं रघुनन्दनः आरुरोह नृपं द्रष्टुं सहसा तेन राघवः सप्राञ्जलिरभिप्रेत्य प्रणतः पितुरन्तिके नाम स्वं श्रावयन् रामः ववन्दे चरणौ पितुः तं दृष्ट्वा प्रणतं पार्श्वे कृताञ्जलिपुटं नृपः गृह्याञ्जलौ समाकृष्य सस्वजे प्रियमात्मजं तस्मै चाभ्युद्यतं सम्यक् मणिकाञ्चनभूषितं दिदेशराजारुचिरं रामाय परमासनं तथासनवरं प्राप्य व्यदीपयत राघवः स्वयैव प्रभया मेरुम् उदये विमलो रविः तेन विभ्राजिता तत्र सा सभापि व्यरोचत विमलग्रहनक्षत्रा शारदी द्यौरिवेन्दुना तं पश्यमानो नृपतिः तुतोष प्रियमात्मजम् अलङ्कृतमिवात्मानम् आदर्शतलसंस्थितं सतं सुस्थितमाभाष्य पुत्रं पुत्रवतां वरः उवाचेदं वचो राजा देवेन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्यां सदृशां सदृशसुतः उत्पन्नस्त्वं गुणज्येष्ठः मम रामात्मज प्रियः त्वया यतः प्रजाश्चेमाः स्वगुणैरनुरञ्जिताः तस्मात् त्वं पुष्ययोगेन यौवराज्यमवाप्नुहि कामतस्त्वं प्रकृत्यैव निर्णीतो गुणवानिति. At 38, when we said Alankritam Ivatmanam, Adarsha Tala Samsthitam. That Adarsha is not that Hindi Adarsha. Sanskrit Adarsha is mirror. Where we have learned this word in Bhagavad Gita? Chapter 2. Yathadarsho malena cha. Did you get it? Where? Chapter 2 only, right? Or chapter 3 or 4? Sorry, I must have missed it. Yatholbena vrito garbha. I think it's 3, no? 3. Yatholbena vrito garbha. It's 3. Got it? Can anybody say the verse number?
Yathulbena. Verse number 38. Yeah, Dhumena Vriyate Vannihi. That one. 38. Yes. So Yathadarsho Malena cha. Venacha. Okay. So over there, Yathadarsha Malena Yeah, cha. that's When the the- mirror is with the dust. Yes. I Saying have this written. Adarsha. So it is not that Ram is some Adarsha and all, we should not think. It's how in the jewels are kept in, something shining is kept in front of the mirror, how much light it will reflect. So like that, Rama's arrival has reflected so much of light in everywhere. In that sense, because he was given a gem-studded asan and gold-studded asan to sit, but Rama, he is himself is so much effulgent, like a mirror would reflect the light is reflecting. So when that Adarsha Tala Samsthitam, when I'm reading that, I went to, if it is with the Mala, nothing is going to reflect. It is Rama, so it's reflecting like that. Just a thought here. Okay, let's go ahead. Continue. Gunavatyaphi tu snehat. Nikhilji? Sorry. गुणवत्यपि तु स्नेहात् Putra vakshyami te hitam. पुत्र वक्ष्यामि ते हितम् Bhuyo vinayamaasthaya. भूयो विनयमास्थाय भवनित्यञ्जितेन्द्रियः भवनित्यञ्जितेन्द्रियः कामक्रोधसमुत्थानि कामक्रोधसमुत्थानि त्यजस्व व्यसनानि च त्यजस्व व्यसनानि च परोक्षया वर्तमानः परोक्षया वर्तमानः वृत्त्या प्रत्यक्षया तथा वृत्त्या प्रत्यक्षया तथा अमात्यप्रभृतिः सर्वाः अमात्यप्रभृतिः सर्वाः प्रजाश्चैवानुरञ्जय प्रजाश्चैवानुरञ्जय ओष्ठागारायुधागारैः कोष्ठागारायुधागारैः कृत्वा सन्निचयान् बहून् कृत्वा सन्निचयान् बहून् गुणवत्यपि तु स्नेहात् पुत्र वक्ष्यामि ते हितम् भूयो विनयमास्थाय भवनित्यञ्जितेन्द्रियः कामक्रोधसमुत्थानि त्यजस्व व्यसनानि च परोक्षया वर्तमानः वृत्त्या प्रत्यक्षया तथा अमात्यप्रभृतिः सर्वाः प्रजाश्चैवानुरञ्जय कोष्ठागारायुधागारैः कृत्वा सन्निचयान् बहून् Correct. To you, an epitome of merits, as you are, I shall tender friendly advice, my son, as follow out of sheer affection, resorting to even greater humility than before. Constantly keep your senses under control and eschew vices born of concupiscence and anger, ruling according both to the indirect and direct methods of governance. Please your ministers and others, namely the army commanders and civic guards, as well as all the people, laying by against future contingencies numerous stores of useful materials, excuse me, such as jewelry, gold, and silver, textiles, and ornaments, along with barns and armories. Just give me a minute.
गुणवत्यपि तु स्नेहात् पुत्र वक्ष्यामि ते हितम् भूयो विनयमास्थाय भव नित्यं जितेन्द्रियः कामक्रोधसमुत्थानि त्यजस्व व्यसनानि च परोक्षया वर्तमानः वृत्त्या प्रत्यक्षया तथा अमात्य प्रभृतिः सर्वाः प्रजाश्चैवानुरञ्जय कोष्ठागारायुधागारैः कृत्वा सन्निचयान् बहून् प्रकृतिर्यः I think it is प्रकृतिः इष्टानुरक्तप्रकृतिः इष्टानुरक्तप्रकृतिः यः पालयति मेदिनीम् यः पालयति मेदिनीम् तस्य नन्दन्ति मित्राणि तस्य नन्दन्ति मित्राणि लब्ध्वामृतमिवामराः लब्ध्वामृतमिवामराः इष्टानुरक्तप्रकृतिः यः पालयति मेदिनीं तस्य नन्दन्ति मित्राणि लब्ध्वामृतमिवामराः. The friends and allies of a monarch who protects the earth with fostering care and whose subjects are not only loved by him as his children but are devoted to him, in their turn exult in the same way as the immortals did on securing nectar. इष्टानुरक्तप्रकृतिः यः पालयति मेदिनीं तस्य नन्दन्ति मित्राणि लब्ध्वामृतमिवामराः तस्मात् पुत्रत्वमात्मानम् त्वं द्वित्वा नियम्यैवं समाचर तच्छ्रुत्वा सुहृदस्तस्य रामस्य प्रियकारिणः त्वरिता शीघ्रमागत्य कौसल्यायै न्यवेदयन् सा हिरण्यञ्जगाश्चैव रत्नानि विविधानि च व्यादिदेशप्रियाख्येभ्यः कौसल्या प्रमदोत्तमा अथाभिवाद्य राजानम् रथमारुह्य राघवः ययौ स्वन्द्युतिमद्वेष्म जनौघैः प्रतिपूजितः तस्मात् पुत्रत्वमात्मानं नियम्यैवं समाचर तच्छ्रुत्वा सुहृदस्तस्य रामस्य प्रियकारिणः त्वरिता शीघ्रमागत्य कौसल्यायै न्यवेदयन् स हिरण्यञ्जगाश्चैव रत्नानि विविधानि च व्यादिदेशप्रियाख्येभ्यः कौसल्या प्रमदोत्तमा अथाभिवाद्य राजानौ रथमारुह्य राघवः ययौ स्वन्द्युतिमद्वेष्म जनौघः प्रतिपूजितः जनौघैः प्रतिपूजितः. Correct. Disciplining your mind, therefore, my son, conduct yourself well as instructed by me. Hearing this and listening to Mother Kausalya, the chums of Sri Ram hastily reported the matter to her, intent as they were on obliging him. The said Kausalya, the foremost of women, bestowed gold as well as cows and jewels of various kinds on those who broke the delightful news to her.
Then bowing to the emperor and mounting the chariot, Sri Ram, a sign of Raghu, retired to his splendid palace, greeted on the way by multitudes of men. तस्मात् पुत्रत्वमात्मानं नियम्यैवं समाचर तच्छ्रुत्वा सुहृदस्तस्य रामस्य प्रियकारिणः त्वरिता शीघ्रमागत्य कौसल्यायै न्यवेदयन् सा हिरण्यं जगाश्चैव रत्नानि विविधानि च व्याधिदेशप्रियाख्येभ्यः कौसल्या प्रमदोत्तमा अथाभिवाद्य राजानं रथमारुह्य राघवः ययौ स्वं द्युतिमद्वेष्म जनौघैः प्रतिपूजितः ते चापि पौरा नृपतेर्वचस्तत् श्रुत्वा तदा लाभमिवेष्टमाशु श्रुत्वा तदा लाभमिवेष्टमाशु नरेन्द्रमामन्त्र्य गृहाणि गत्वा नरेन्द्रमामन्त्र्य गत्वा देवान् समानर्चुरभिप्रहृष्टाः देवान् समानर्चुरभिप्रवृष्टाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये आदिकाव्ये अयोध्याकाण्डे तृतीयः सर्गः हरि ओम् तत्सत् अयोध्याकाण्डे तृतीयः सर्गः हरि ओम् तत्सत् ते चापि पौरा नृपतेर्वचस्तत् श्रुत्वा तदा लाभमिवेष्टमाशु नरेन्द्रमामन्त्र्य गृहाणि गत्वा देवान् समानर्चुरभिप्रहृष्टाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे तृतीयः सर्गः हरि ओम् तत्सत्. Immensely delighted to hear the said announcement of the king, even as one would feel on being promised a coveted boon and taking leave of emperor. The aforesaid citizens too speedily returned to their respective dwellings and duly worship the gods in order that Sri Rama's installation may be concluded without any let or hindrance. Thus ends Canto 3 in Ayodhya Kanda of glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. Te chapi paura nrupatervachastat shrutva tada labhamiveshtamashu नरेन्द्र मामन्त्र्य गृहाणि गत्वा देवान् समानर्चुरभिप्रहृष्टाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे तृतीयः सर्गः हरि ओम् तत्सत् Shri Sita Ramachandrarpanamastu. It is immense Kripa. We have completed the chapter well before the daily Gita's time. We have enough time. And next week, we don't have a session. About 3 weeks we don't have till I come back. I'm not sure when it is. Whether I can return to Kerala, that means we'll start sooner. But if I go to Mumbai, then it will be still delayed. So at least 3 weeks we don't have. And we have enough material to sit and revise though, and sit and memorize so many things. So we'll continue that sadhana as well. Let's see. And of course, I'll keep updated and posting as the yatra progresses. We'll stop for today. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः
Harihi Om. Shri Sita Ramachandrarpanamastu. Hari Om everyone. See you all in 3 weeks time. Good trip. Hari Om. Shaji. Hari Om. Thank you, Sri. Thank you. Hari Om. Thank you. Thank you.